बिल्विने च भवदिने च नमो पर्विणे च मरुदिने सुदाय च सुरदेनाय च नमो गन्धर्याय च अनन्याय च नमो ऋषवे च प्रवृषाय च नमो दिगन्धिने चेदुदिपने च नमस्तीक्षणे भवे चायुधिने च नमः सायुधाय नन्दने च नमः आद्याय नव्याय च नमः काट्याय च निष्ठाय च नमः कुल्याय च साध्याय च नमो नारेयाय च वैशन्ताय च नमः कोट्याय च हर्याय च नमः विद्याय च ताप्याय च नमो द्वितीयाय च नमो तृतीयाय च वर्ग्याय च नमो वात्याय च रेह्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताय च अरुणाय च नमः संगमे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दुरेवदाय च नमो हरिणीयसे च नमो कृष्णेभ्यो हरिकेशाय च शिवधराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः सीत्याय च कूल्याय च नमः सव्याय च वेल्याय च नमः सिकद्याय च प्रवासाय च नमः किमूषिलाय च क्षाणाय च नमः भवते च पुरुषये च नमः हिरण्याय च प्रवद्याय च नमः प्रद्याय च गोष्ठ्याय च नमः स्तुत्याय च वेष्ट्याय च नमः वेदनाय च विवेक्याय च नमः काट्याय च कपालेश्वाय च नमः अष्ट्याय च हृद्याय च नमः पापुज्याय च रस्याय च नमः लोप्याय च लोप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशाय च नमः विद्यमानाय च नमः